श्रीमद् वाल्मीकि रामायणं सुंदरकांडं त्रिपञ्चाशः सर्गः। तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मनः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। सम्यक् गुप्तं हि भवता दूतवद्या विगार्हिता, अवश्यं तु वदाय यान्यः क्रियतामस्य निग्रहः। कपीनां किल लाङ्गूलम् इष्टं भवति भूषणं, तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यन्त्वमुं दीनम् अङ्गवैरूप्यका कर्षितं सुमित्र ज्ञातयः सर्वे बान्धवा सुसुहृज्जनाः। आज्ञापय द्राक्षसेन्द्रः पुरं सर्वं सवत्वरं, लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसा कोपकर्कशाः, वेष्टन्ते तस्य लाङ्गूलं जीर्णैः कार्पासिकैः पटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः, शुष्कमिन्धनमासाद्य वनेष्विवहुताशनं, तैलेन परिशिच्यात तेऽग्निं तत्रोपपादयन्। लाङ्गूलेन प्रदीप्तेन राक्षसांस्थान ताडयत्। रोषमर्षपरीप्तात्मा बालसूर्य समाननः लाङ्गूलं संप्रदीप्तं तु द्रष्टुं तस्य हनुमतः। सभूय संगतैः क्रूरैः राक्षसैर्हरिपुङ्गवः, सहस्री बालवृत्ताश्च जग्मुः प्रीतिं निशाचराः। निबद्धः कृतवान् वीरस् तत्कालसदृशीं मतिं, कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः। चित्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः। यदि भर्तृहिता अहिताताय चरन्तं भर्तृशासनान्, निबध्नन्तु दुरात्मानो न तु मे निष्कृतिः कृता। सर्वेषामेव पर्याप्ता राक्षसानामहं युधि, किं तु रामस्य प्रीत्यर्थं विषहिष्येऽहमीदृशं। लङ्का चारयितव्या मे पुनरेव भवेदिति, रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानतः। अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये, कामं बध्नन्तु मे भूयः पृच्छस्यो दीपनेन च। पीडां कुर्वन्ति रक्षांसि न मेऽस्ति मनसः श्रमः। ततस्ते संवृताकारं सत्त्ववन्तं महाकपिम् परिगृह्य ययुर्हृष्टा राक्षसा कपिकुञ्जरम्। शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः, राक्षसा क्रूरकर्माणश्चारयन्ति स्म तां पुरीम्। अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दमः, हनुमान् चारयामास राक्षसानां महापुरीम्। यथा पश्यद्विमानानि विचित्राणि महाकपिः, संवृतान् भूमिभागांश सुविभक्तांश चत्वरान् रत्यांश गृहसंवादाः कपि शृङ्गाटकानि च। तथा रत्योपरत्याश्च तथैव च गृहान्तरान्, चत्वरेषु चतुष्केषु राजमार्गे तथैव च। घोषयन्ति कपिं सर्वे चारयित्येव राक्षसाः, श्रीबालवृद्धा निर्जग्मुः तत्र कुतूहलान्। तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः, दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः। राक्षस्य विरूपाक्षः संशूर्देव्या तदा प्रियं, यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः। लाङ्गूलेन प्रदीप्तेन स एष परिणीयते, श्रुत्वा तद्वचनं क्रूरम् आत्मा
आत्मा पहरन नोपतम वैदेही शोक संतप्ता उताशनम उपागत उपागम लंगा लंगा लाभि लंगा लाभि मुखी तस्य सात तदासीन महाकपे उपतस्ते विशालाक्षी प्रयताह व्यवाहनम यदस्ति पति शुश्रूषा यदस् यद्यस्ति चरितम लप्तपह यदिवा फेकप फेकपत्नी त्वं शीतो भव हनुमतः यदि किञ्चिदनुक्रोशस् तस्य यप्यस्ति धीमतः यदि वा भाग्यशेषो मे शीतो भव हनुमतः यदि मां वृत्तसम्पन्नां तत्समागमलालसां सविज विजानाति धर्मात्मा शीतो भव हनुमतः यदि मां तारये दार्यः सुग्रीवः सम्यस् सत्य संगरह अस्मा दुःखा दुःखाम्बुसरोजा चीतो भव हनुमतः ततस्तीक्ष्ण तीक्ष्णाचिर व्याघ्रः प्रदक्षिण शिको नलः जज्वाल मृगशावाक्ष्यः शंसनिव शुभं कपे हनुमञ्जनकैश्चैव पुञ्छानलयुतो नीलः भवौ स्वास्य स्वास्थ्यकरो देव्या प्राली प्रालेया नील नील प्राये नील शीतक शीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तो अग्निरयं कस्मान् न मां दहति सर्वतः दृश्यते च महाज्वालः करोति च न मे रुजं शिशिरस्येव सन्पातो लाङ्गूलाग्ने प्रतिष्ठितः अथवा प्रदितं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतस्सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्थं सम्भ्रमस्तादृश तादृक्किमग्निर्न करिष्यति सीतायाश्चानृशस्येन तेजसा राघवस्य च वितुष्य मम सख्येन न मां दहति पावकः भूयस्स चिन्तयामास मुहूर्तं कपिकुञ्जरः कथमस्मद् विद्यस्य हे बन्धनं राक्षसाधमैः प्रतिक्रियास्य युक्ता स्यात् सति मह्यं पराक्रमे ततच्छित्वा च तान् पाशान् वेगवान् वै महाकपिः उत्पपाप्तात् वेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतम् विभक्त रक्षस संवादं मास साधानि आत्मजः सभूत्वा शैल संकाशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तो बन्धनान्यवशातय विमुक्तश्चाभवच्छ्रीमान् पुनः पर्वतसन्निभः वीक्षमानश्च ददृशे परिगम ते तोरणाश्रितं सतं गुह्य महाबाहुः कालाय सम परिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः सतान्निहत्वारण चण्ड विक्रमः समीक्षमान पुनरेव लङ्कां प्रदीप्त लाङ्गूलकृतात् चिमाली प्रकाशितादित्य इवां चिमाली इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे त्रिपञ्चाशः सर्गः।